श्रीमंचम विराजमानान् गुणगण गरिम गरिष्ठान् विशेषतः शब्दशास्त्र पारावारिणान् आचार्य प्रवरान् एकतंत्रेण प्रणिपत्य अथ च पुरतः उपस्थितान् सर्वान् विदुषः अभिवन्द्य अंतरंग बहिरंग विमर्श इति विषयम् अधिकृत्य किंचित् वक्तुम् ईहामहे। भवन्तः सर्वे विदितवेदितव्याः वर्तन्ते। सूत्राणां प्रवृत्त्यर्थं परिभाषाः अत्यन्तम् उपयोगिन्यः भवन्ति। व्यवस्थायै च अत्यन्तम् उपयोगः वर्तते। व्याकरणशास्त्रे अंतरंग बहिरंग पदार्थयोः महान् विमर्शः जातः। स्पष्ट रूपेण अंतरंगत्वस्य किं स्वरूपम् एकमेव लक्षणम् इति कुत्रचित् न प्रतिभाति, अपितु प्रतिलक्ष्यं यत्र लक्ष्ये काचित् अस्ति समस्या तदनुगुणं काचित् किञ्चित् अंतरंगत्वस्य परिष्कारः कृतः। तं परिष्कारम् अधिकृत्य तत्र लक्ष्यानुसारि व्याख्यानम् अभिहितं तत्तद् आचार्यैः। परिभाषेन्दु शेखरस्थे बाधबीज प्रकरणे प्रथमा ही परिभाषा भवति परिणत्यान्तरंग अपवादानाम् उत्तरोत्तरं बलीयः। परिभाषार्थस्तु पूर्व शास्त्र प्रतिपाद्यस्य उत्तर शास्त्र प्रतिपाद्येन बाधः भवति इति सामान्योऽर्थः। तत्र अंतरंग शास्त्रस्य बलवत्वं कथमिति परिणत्याभ्याम् अंतरंगं बलवत् भवति। अवतरण प्रसंगे तु नित्यादपि अंतरंगं बलीयः अंतरंगे बहिरंगस्य असिद्धत्वात् इति ग्रंथकारः अवोचत्। तत्र नित्यादपि अपि न परस्यापि संग्रहः परिणत्याभ्याम् अंतरंगं बलवद्भवति इति तु सामान्यार्थः। परिभाषा वर्तते असिद्धं बहिरंगम् अंतरंगे। असिद्धं न सिद्धं असिद्धं न निष्पन्नम् अनिष्पन्नम् इति अर्थः। आदौ अंतरंग शब्दः कः? अत्र घटकीभूताः ये शब्दाः यौ शब्दौ उपात्तौ विद्येते तयोः कोऽर्थः विलिखितः, को सादिषु च यः अर्थः कः वर्तते इति चिन्तयामश्चेत् तत्र अंतरशब्दः अव्ययं, मध्यार्थकः अंगशब्दः तत्र व्याकरणशास्त्रे अंगसंज्ञा भवति, किंच गात्रैकदेशे अपि अंगशब्दस्य व्यवहारः दरीदृश्यते। किंतु अत्र शास्त्रे अंगशब्दः न गात्रैकदेशवाची अपितु निमित्तवाची इति भगवान् भाष्यकारः ब्रवीति। खरवसानयोर्विसर्जनीयः इति सूत्र प्रसंगे तत्र अंगशब्दः उपकारकवाची इति। उपकारकवाची इत्युक्ते पारार्थ्यात् तत्र उपकारकत्वं भवति इति आशयः। तदेव फलितार्थपरतया आचार्यः लिखति तत्र निमित्त इति। तर्हि अन्तः मध्ये अंगं निमित्तं यस्य तदन्तरंगम्, तथैव बहिः बहिर्भूतं अंगं निमित्तं यस्य तद्बहिरंगम्। लक्षणं चर्चयामश्चेत् अंतरित्युक्ते अवध्यंसे नित्यसाकाङ्क्षत्वात् तस्य मध्ये इति। तदा ब्रवीति नागेशः मूले बहिरंग शास्त्रीय निमित्त समुदाय मध्ये। कस्य मध्ये? बहिरंग शास्त्रीय निमित्त समुदाय मध्ये। बहिरंग शास्त्रीय निमित्त समुदाय मध्ये निमित्तं यस्य तद्भवति अंतरंगम, तथैव बहिर्भूतानि निमित्तानि यस्य तद्भवति बहिरंगम। एवञ्च अंतरंग बहिरंगयोः लक्षणे परस्परम् अन्योन्याश्रयात् एतस्य लक्षणत्वं न संघटते। कुतः इति चेत् अंतरंग लक्षणे बहिरंगस्य प्रवेशः, बहिरंग लक्षणे अंतरंगस्य प्रवेशः। अतः इदं लक्षणं न अपितु स्वरूप परिचायक। यथा समास प्रकरणे वैयाकरण भूषण सारे भवन्तः पठन्ति पूर्व पदार्थ प्रधानादि अव्ययी भावः इति रीत्या इवानि लक्षणानि न सन्ति अपितु स्वरूप परिचायकानि। तथैव रेखा गवयवदा स्थितः इति रीत्या तत्रैव वर्णितं
तथैव अत्र अन्योन्याश्रयात् दोषग्रस्तत्वात् लक्षणानि न सन्ति इति आशयः। तर्हि आदौ विवेचनीयम् अन्तरङ्गत्वं नाम किम्? किञ्चित् परिष्कृतं वा? वदति आचार्यः, स्वप्रवृत्तौ निमित्तत्वेन आश्रियमाणो यावान् शब्दसमुदायः तद्विशिष्टत्वं स्वापेक्षया अन्तरङ्गत्वम् इत्यर्थः। तथैव स्वप्रवृत्तौ निमित्तत्वेन आश्रियमाणो यावान् शब्दसमुदायः तद्विशिष्टत्वं बहिरङ्गत्वम्। केवलं भेदः सम्बन्धगत वैशिष्ट्यस्य। वैशिष्ट्यं च अंतरंगलक्षणे स्वघटकनिमित्तकत्वं स्वघटकेतरा निमित्तकत्वम् इति उभय संबंधेन। बहिरंगलक्षणे स्वनिमित्तकत्वं स्वघटकेतर निमित्तकत्वम् इति उभाभ्यां संबंधाभ्यां तत्र वैशिष्ट्यम् अधिगन्तव्यम्। अस्तु तावत् स्वप्रवृत्तौ अंतरंगलक्षणे स्वशब्देन बहिरंगस्य ग्रहणं, बहिरंगलक्षणेन स्वशब्देन अंतरंगस्य ग्रहणम्। आदौ उदाहरणं कथं कुत्र लक्षणं संघटते संघटनाय उदाहरणं प्रस्तौमि। ग्रामणिना इति ग्रामणी शब्दात् तृतीयायाः एकवचने ग्रामणी टा ग्रामणी आ इत्यवस्थायां ह्रस्व नपुंसके प्रातिपदिकस्य इति सूत्रेण ह्रस्वः प्रसक्तः, किंच इकोचि विभक्तौ इति शास्त्रेण नुमः प्रसक्तिः विद्यते। उभयोः प्राप्तयोः सतोः कतरेण भाव्यम् इति विचिकित्सायां ग्रन्थकारः तत्र सिद्धान्ते ब्रवीति किं ह्रस्वस्य अन्तरङ्गत्वात् आदौ ह्रस्वः पश्चात् तत्र नुमः एवञ्च ग्रामणिना इति सिद्ध्यति। अत्र स्वप्रवृत्तौ इत्यत्र बहिरङ्गशास्त्रं सिद्धान्ते बहिरङ्गशास्त्रम् इकोचि विभक्तौ इति शास्त्रम्। तत्र निमित्तत्वेन आश्रियमाणः शब्दसमुदायः ग्रामणी आ इति समुदायः। स्वप्रवृत्तौ निमित्तत्वेन आश्रियमाणो यावान् शब्दसमुदायः तस्य वैशिष्ट्यं यत्र भवति तदपेक्षया अन्तरङ्गम् इति व्यवहर्तव्यम्। तत्र ग्रामणी आ इति समुदायः तस्य वैशिष्ट्यं कथं तत्र ह्रस्व नपुंसके इति शास्त्रीयोद्देशतावच्छेदकाक्रान्ते ग्रामणी इति शब्दे गच्छति इति इदानीम् अवगन्तव्यम्। कथं स्वघटकत्वं स्वघटकनिमित्तकत्वं स्वघटक ग्रामणी आ इति एतस्य समुदायस्य घटकीभूतः ग्रामणी इति शब्दः। निमित्तकत्वेन स्वघटकनिमित्तकत्वम् इति प्रथमं लक्षणं संघटितं, किंच स्वघटकेतरा निमित्तकत्वं तस्य समुदायस्य घटकीभूतौ द्वौ शब्दौ द्वे पदे तत्र ग्रामणी इति प्रथमम् आ इति द्वितीयं तदितरत् सर्वम् उदासीनमिति तद् अघटितत्वमत्र आगतम्। अतः अंतरंगं ह्रस्व नपुंसके प्रातिपदिकस्य इति शास्त्रस्य अंतरंगत्वं स्पष्टतया जायते। तथैव बहिरंगत्वं कथम् इकोचि विभक्तौ इत्यस्य शास्त्रस्य बहिरंगत्वं कथं ज्ञेयं। स्वप्रवृत्तौ निमित्तत्वेन आश्रियमाणो यावान् शब्दसमुदायः। स्वप्रवृत्तौ इत्युक्ते अंतरंगशास्त्रप्रवृत्तौ आश्रियमाणो यावान् शब्दसमुदायः ग्रामणी इत्येव समुदायः खलु अस्मिन् लक्ष्ये। तर्हि ग्रामणी इति समुदायः तत्र स्वघटकत्वं गतं, किंच स्वघटकेतर आ इति वर्तते तद् निमित्तकत्वम् आगतम्। अतः इकोचि विभक्तौ इत्यस्य शास्त्रस्य बहिरंगत्वं सुस्पष्टं सुतरां जायते। इदानीं चिन्तयामः, प्रायः वयं पठामः व्याकरणशास्त्रे कुत्रचित् शीघ्रोपस्थितिकत्वम् अन्तरङ्गत्वं, कुत्रचित् अल्पापेक्ष बहुवापेक्षिति विषये नादर्तव्यं भाष्यकर्ता खण्डितत्वात्, कुत्रचित् अयमपि व्यवहारः, कुत्रचित् पूर्वोपस्थितिनिमित्तकत्वम् अन्तरङ्गत्वम्, अपरनिमित्तकत्वम् अन्तरङ्गत्वम्, अन्तरङ्गत्वं परनिमित्तकत्वात् बहिरङ्गत्वं। तर्हि अयं परिष्कारः कस्य लक्षणस्य? अत्र यद् संसाधितं लक्षणं तत्र सर्वेषां परिष्कारः वा तन्न। कथमिति अन्तर्भूतनिमित्तकत्वम् अन्तरङ्गत्वम् इत्यस्यैव परिष्कारः। तर्हि इदानीं ग्रामणी इति, यतोहि ग्रामणी इत्यस्मिन् सन्दर्भे ग्रन्थकारः लिखति इदं चान्तरङ्गत्वस्य नित्यावधिकबलवत्वे उदाहरणम्। नित्यावधिकबलवत्वे उदाहरणम् इति दत्तं। कथमिति नुमः कृताकृतप्रसङ्गित्वात् नित्यत्वम् आगतमिति।
हर्षे कृते अकृतेपि नुमः प्रसक्तिः विद्यते अतः नित्यो विधिः नुम विधायक विधिः इति रीत्या तस्य नित्यत्वम् आगतं नित्याद् अन्तरङ्गं बलीयः इत्यस्य उदाहरणं। किञ्च अत्र नित्यावधिक बलवत्व इत्येव तत्र दत्तं, तत्रापि निवेश्यं किञ्चित् परादपि इत्यस्य उदाहरणं भवितुमर्हति। यतोहि हर्षो नपुंसके प्रातिपदिकस्य इति सूत्रापेक्षया इकोचि विभक्तौ इति शास्त्रस्य परत्वम् अस्ति, अतः परत्वादपि इत्यस्य उदाहरणं भवितुमर्हति। यद्यपि ग्रन्थकृता तत्र पराद् अंतरंगस्य बलवत्वे उदाहरणं रियति धीयति रियति इति उदाहरणं दत्तम्। इदानीम् अपरोपि पक्षः अत्र चिन्तनीयः। ग्रामणी इति प्रयोग संदर्भे ग्रामणीया इति दत्तं, केनचित् टीकाकारेण उक्तम् इदम् उदाहरणं नास्ति, उदाहरणस्य नास्ति औचित्यमिति। कथम्? अस्तु, तत्र महान् विचारः एतस्यां परिभाषायां विलसन्ति इति भवन्तः वेदितव्याः विपश्चितः। तत्र एतस्य एषा परिभाषा ज्ञापक सिद्धा लोक न्याय सिद्धा च। यथा लोके अयं व्यवहारः पुरतः दरीदृश्यमानो भवति, किं मनुष्यः प्रातरुत्थाय आदौ शरीरकार्याणि करोति, ततः पश्चात् सुहृदां सम्बन्धनाम् इति रीत्या अन्तरङ्गत्वस्य बलवत्वे अन्तरङ्गत्वस्य बलवत्वम् अस्माभिः दृश्यते, अतः लोकन्याय सिद्धा इयम्। किञ्च वाह ऊठ इति सूत्रस्थेन ऊठग्रहणेन इत्येषा परिभाषा ज्ञापिता, सपाद साप्ताध्यायीस्थेन सूत्रस्थ पदेन एषा परिभाषा ज्ञापिता, अतः त्रिपाद्याम् एतस्याः संचारो न भवति इत्यपि एकः पक्षः तत्र विलसति। कार्यकाल पक्षेपि न भवति, यतोहि यथोद्देशपक्षे तत्र तद्देशदेशीयत्व कार्यकाल पक्षे तद्देशदेशीयत्व व्यवहारः इति अस्माभिः सर्वैः आद्रियते। कार्येण काल्यते स्वसन्निधिं प्राप्यते इति कार्यकाल पक्षः, तो कार्यकाल पक्षेपि न प्रवृत्तिः इति महता कंठेन आचार्येण नागेशेन तत्र परिभाषेन्दुशेखरे चर्चितम्। किञ्च ज्ञापकावसरे वाह उठ इति प्रयोग संदर्भेपि तत्र ढित्वस्य किञ्चित् अन्यत् फलं वा स्वरादिकं फलं वा किञ्च पुगन्त लघुपदस्य इत्यत्र सार्वधातुकार्धातुके तदनन्तराव्यवहित पूर्वत्व विशिष्टस्य इकः गुणेति कृत्वा अङ्गस्य विशेषणं साक्षात् तत्र इकः वा इति रीत्या तत्रापि कश्चन महान् गरीयान् विचारः दृश्यते। एवञ्च अनेके इतरेपि विचाराः दृश्यन्ते। वस्तुतः निष्कर्षं चेत् वदामः तर्हि अयमेव निष्कर्षः यावता अनेन अल्पीयसा कालेन अधीतं तद् आगतं पुरतः। लक्ष्यानुसारी एतत् सर्वं व्याख्यानमिति। कुत्र शीघ्रोपस्थितिकत्वं, यतोहि आन्तर्यम् अनेकविधं, कुत्रचित् दैशिकं कुत्रचित् कालिकं। पट्व्या मृद्व्या इत्यादि सुस्थलेषु तत्र पूर्व उपस्थितिकत्वात् अन्तरङ्गत्वमिति रीत्या दैशिकं, विलम्बोपस्थितिकत्वेन तत्र खट्वोडहगादौ इत्यादि सुस्थलेषु बहिरङ्गत्वम् इत्यादि तत्र व्यवस्था वर्तते। अत्रैव उक्त्वा विरमामि। धन्यवादः।